शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। हरिः ओं। कालभैरव सहस्रनाम स्तोत्रम् उड्डामरेशतन्त्रं श्रीगणेशाय नमः। कैलासशिखरे रम्ये देवदेवं जगद्गुरुं प्रपच्छ पार्वतीकान्तं स्करं लोकनायकं। पार्वत्युवाच देवदेव महादेव सर्वज्ञसुखदायक आपदुःखदारिद्र्यादिपीडितानां नृणां विभो यद्वित्तं सुखसम्पत्तिधनधान्यकरं सदा विशेषतो राजकुले शान्तिपुष्टिप्रदायकं बालग्रहादिशमनं नानासिद्धिकरं नृणां नोक्तपूर्वञ्च यन्नाथ ध्यानपूजासमन्वितं वक्तुमर्हस्य शेषेण ममानन्दकरं परम्। ईश्वर उवाच स्तवराजं महामन्त्रं भैरवस्य शृणुप्रिये सर्वकामार्थदं देवी राजभोगप्रदं नृणां स्मरणात् सर्वराजस्य भूतप्रेतपिशाचकाः विद्रवन्त्यभिभूतोभिताः कालरुद्रादिवप्रजाः एकतः पन्नगाः सर्वे गरुडश्चैकतस्तथा एकतो घनस्घताश्चण्डवातो यथैकतः एकतः पर्वताः सर्वे दम्भोलिस्त्वेकस्तदा एकतो दैत्यस्घताह्यकतः स्यात् सुदर्शनम् एकतः काष्ठस्घता एकतोऽग्निकणो यथा घनान्धकारस्वेकत्र तपनस्त्वेकतस्तथा तथैवास्य प्रभावस्तु स्मृतमात्रेण दृश्यते। स्तवराजं भैरवस्य जपात् सिद्धिमवाप्नुयात् लिखितात् स्वयद्गृहे देवी स्थापितं स्तवमुत्तमं तद्गृहं नाभिभूयेत भूतप्रेतादिभिर्गर्हैः साम्राज्यं सर्वसम्पत्तिः समृद्धि लभ्यते सुखं तत्कुलं नन्दते पुंसां पुत्रपौत्रादिभिर्दृढं। पार्वत्युवाच यस्त्वया कथितो देवभैरवः स्तोत्रमुत्तमम् अगण्य महिमा सिन्धुः श्रुतो मे बहुधा विभो तस्य नामान्यनन्तानि प्रयुतान्यर्बुदानि च सन्ति सत्यं पुराज्ञातं मया वै परमेश्वर सारात् सारं समुद्धृत्य तेषु नामसहस्रकं ब्रूहि मे करुणाकान्त ममानन्दवर्धन यन्नित्यं कीर्तयेन्मर्त्य सर्वदुःखविवर्जितः सर्वान् कामान् वाप्नोति सर्वसिद्धिविन्दति साधकः श्रद्धया युक्तः सर्वाधिक्योऽर्कसज्जुतिः अप्रदृश्यश्च भवति सङ्ग्रामङ्गानमूर्धति नाग्निचोरभयं तस्य ग्रहराजभयं न च मारीभयं तस्य व्याघ्रचोरभयं न च शत्रूणां शस्त्रसङ्घाते भयं क्वापि न जायते आयुरारोग्यमैश्वर्यं पुत्रपौत्रादिसम्पदा भवति कीर्तनाद्यस्य ब्रूहि करुणाकर। ईश्वर उवाच नाम्नां सहस्रं दिव्यानां भैरवस्य भवत्कृते वक्ष्यामि तत्त्वतः सम्यक् सारात् सरतरं शुभं सर्वपापहरं पुण्यं सर्वोपद्रवनाशनं सर्वसम्पत्प्रदं चैव साधकानां सुखावहं सर्वमङ्गलमाङ्गल्यं सर्वव्याधिनिवारणम् आयुःकरं पुष्टिकरं श्रीकरं च यशस्करं भैरवस्तव राजस्य महादेव ऋषिः स्मृतः भैरवो देवतानुष्टुप्छन्दश्चैव प्रकीर्तितं सर्वकार्यप्रसिद्ध्यर्थं प्रीत्यये भैरवस्य हि करिष्येऽहं जपमिति सङ्कल्प्यादौ पुमान् सुधेः ऋषिः शिरसि विन्यस्य छन्दस्तु मुखतोऽन्यसेत् देवतां हृदयेऽन्यस्य ततो न्यासं समाचरेत् भैरवं शिरसिन्यस्य ललाटे भीमदर्शनं नेत्रयो भूतहननं सारमेयानुगं भ्रुवोः कर्णयोर्भूतनाथं च प्रेतवाहं कपोलयोः नासापुटोष्ठोश्चैव भस्माङ्गं सर्वभूषणम् अनादिभूतमासे च शक्तिहस्तङ्गले न्यस्येत् स्कन्दयेर्दैत्यशमनं बाह्वोरतुलतेजसं पाण्योः कपालिनं न्यस्य हृदये मुण्डमालिनं शान्तं वक्षस्थले न्यस्तस्तनयोः कामचारिणम् उदरे च सदा तुष्टं क्षेत्रे सम्पार्श्वयोस्तथा क्षेत्रपालं पृष्ठदेशं क्षेत्रेज्ञं नाभिदेशके पापौघनाशं कक्ष्यां बटुकं लिङ्गदेशके गुदे रक्षाकरं न्यस्य तथोर्वो रक्तलोचनं जानुनीर्घुर्झुरारावं जङ्घयो रक्तपायनं गुल्फयो पादपासिद्धं पादपृष्ठे सुरेश्वरं
आपादमस्तकं चैव आपदुद्धारकं न्यसेत्। पूर्वे डमरुहस्तं च दक्षिणे दण्डधारिणं खड्गहस्तं पश्चिमे च घण्टावादिनमुत्तरे आग्नेयामग्निवर्णं न च नैऋत्ये च दिगम्बरं वायव्ये सर्वभूतस्थमीशान्ये चाष्टसिद्धिदम् ऊर्ध्वं केचरणं यस्य पाताले रौद्ररूपिणम् एवं विन्यस्य देवेशि षड्गशुर्ततो न्यसेत्। हृदये भूतनाथाय आदिनाथाय मूर्धनि आनन्दपदपूर्वाय नाथायाधशिखालये सिद्धिसाम्बरनाथाय कवचे विन्यस्येस्तथा सहजानन्दनाथायन्यस्ये नेत्रत्रये तथा निसीमानदनाथाय अस्त्रै चैव प्रयोजयेत्। एवं न्यासविधिं कृत्वा यथावत् तदनन्तरं ध्यानं तस्य प्रवक्ष्यामि। यथा ध्यात्वा पठेन्नरः शुद्धस्फटिकस्कसं सहस्रादित्यवर्चसं नीलजीमूतस्कसं नीलजानसमप्रभम् अष्टबाहुं त्रिनयनं चतुर्बाहुं द्विबाहुकं दशबाहुमधोग्रं च दिव्याम्बरपरिग्रहं दंष्ट्राकरालवदनं नौपुरारावस्कलं भुजङ्गमेखलं देवमग्निर्वर्णं शिरोरुहं दिगम्बरमाकुरीशं वटुकाक्षां महाबलं खट्वामसिपासं च शूलं दक्षिणभागतः डमरुं च कपालं च वरदं भुजगं तथा आत्मवर्णसमोपेतं सारमेयसमन्वितम् एवं ध्यात्वासो सन्तुष्टो जपात् कामन्वाप्नुयात् साधकः सर्वलोकेषु सत्यं सत्यं न संशयः आनन्दसर्वगीर्वाण शिरो शृङ्गाङ्गसगिनः भैरवस्य पदाम्भोजं भूयस्तन्नौमि सिद्धये। ओं भैरवो भूतनाथस्य भूतात्मा भूतभावनः भूतावासो भूतभतिर्भूरिधो भूरिदक्षिणः भूताध्यक्षो भूधरेशो भूधरो भूधरात्मजः भूपतिर्भास्करिभीरुर्भीमो भूतिर्विभूतिदः भूतो भूकम्पनो भूमिर्भौमो भूताभिभावकः भगनेत्रो भवो भोक्ता भूदेवो भगवानभिः भस्मप्रियो भस्मसायि भस्मोद्धूलितविग्रहः भर्गः शुभांगो भव्यश्च भूतवाहनसारथिः भ्राजिष्णुर्भोजनं भोक्ता भिक्षुर्भक्तिर्जनप्रियः भक्तिगम्यो भृङ्गिरिटिर्भक्त्या वेदितविग्रहः भूतचारी निशाचारी भेतचारी भयानकः भावात्मा भूर्भुवो लक्ष्मीर्भानुर्भीमपराक्रमः पद्मगर्भो महागर्भो विश्वगर्भा स्वभूरभूः भूतलो भुवनाधीशो भूतिकृद्भ्रान्तिनाशनः भूतिभूषितसर्वाङ्गो भूषयो भूतवाहनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रविघ्ननिवारिणः क्षान्तः क्षुद्रः क्षेत्रपश्चः क्षुद्रघ्नः क्षुयः सक्षमी क्षोभनो मारणस्तंभी मोहनो जृम्भनो वशी क्षेपणः क्षान्तिदः क्षामः क्षमा क्षेत्रं क्षरोक्षरः कलः कालसमनः कलाकाष्ठा तनुः कविः कालः कराली कली कपाली कमनीयकः कालकालः कृत्तिवासाः कपर्धी कामशासनः कुबेरबन्धो कामात्मा कर्णिकारप्रियः कविः कामदेवः कामपालः कामीकान्तः कृतागमः कल्याणः प्रकृतिः कल्पः कल्पादिः कमलेक्षणः कमण्डुधरः केतुः कालयोगी त्वकल्मषः करणं कारणं कर्ता कैलासपतिरीश्वरः कामारिः कश्यपोनादि किरीटी कौशिकस्तथा कपिलः कुशलः कर्ता कुमारः कल्पवृक्षकः कलाधरः कलाधीशः कालकण्ठः कपालभृत् कैलासशिखरावासः क्रूरः कीर्ति विभूषणः कालज्ञानी कलिघ्नश्च कंपितः कालविग्रहः कवची चची कुंडी कुंडली कर्यकोविदः कालभक्षः कल्करिः किनीकृतवासुकिः गणेश्वरस्य गौरीशो गिरीशो गिरिबान्धवः गिरिधन्वा गुहो गोप्ता गुणराशिर्गुणाकरः गम्भीरो गहनो गोसा गोमानो मन्ता मनोगतिः श्रीशो गृहपतिर्गोप्ता गौरो गव्यमयः खगः गणग्राही गुणग्राही गगनो गह्वराश्रयः अग्रगण्येश्वरो योगी खट्वाङ्गी गगनालयः अमोघो मोघफलदो खण्डरावो घटिप्रियः चन्द्रपीडश्चन्द्रमौलिश्चित्रवेशश्चिरन्तनः चतुश्चयश्चित्रबाहुरचलश्चिन्नसंशयः चतुर्वेदश्चतुर्बाहुश्चतुरश्चतुरस्प्रियः चामुण्डाजनकश्चक्षुश्चलचक्षुरच्छलः अचिन्त्यमहिमाचिन्त्यश्चराचर
चरित्रगुः चन्द्रश्चन्द्रश्जवनश्चित्र आचार्यस्य चतुर्मुखः ओजस्तेजो द्युतिधरो जितकामो जनप्रियः अजातशत्रुरोजस्वी जितकालो जगत्पतिः जगदादिरजो जातो जगदीशो जनार्दनः जननो जन्मादिरार्जुनो जन्मविजयी जन्मादिपोजटिर्ज्योतिर्जन्म मृत्युजरापहः जयो जहरी ज्योतिष्मान् जानकर्णो जगद्धितः जमदग्निर्जलनिधिर्जटिलो जीवितेश्वरः जीवितान्तकरो ज्येष्ठो जगन्नाथो जनेश्वरः त्रिवर्गसाधनस्तार्क्ष्यस्तरनिस्तन्तुवर्धनः तपस्वी तारकस्त्वष्टा तीव्रश्चात्मसंस्थितः तपनस्तापसन्तुष्टश्चात्मयोनिरतीन्द्रियः उत्तारकस्तिमिरहातीव्रानन्दस्तनून पातु अन्तर्हितस्तमिस्रश्चस्तेजोमयि स्तुतिः तरुस्तीर्थरस्त्वष्टा तत्त्वविदुत्तमः तेजोराशिस्तुम्भवीनस्त्वतिथिरतिथिप्रियः आत्मयोगसमान्मातस्तीर्थदेवशिलामयः स्थानदः स्थापितः स्थाणुः स्थविष्टः स्थविरः स्थितः त्रिलोकेशः त्रिलोकात्मा त्रिशूलः त्रिदशाधिपः त्रिलोचनः त्रयीवेद्यः त्रिवर्गस्थः त्रिवर्गदः दूरस्रवा दुष्कृतघ्नो दुर्धर्षो दुस्सहोदयः दृढपारि दृढो वेदो दृढो देवो देवदेवो दुन्दुभः दीर्घायुधो दीर्घतपो दक्षो दुःस्वप्ननाशनः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरासदः दमो दमयितादान्तो दातादानन्दयाकरः दुर्वासाद्रिर्देवकार्यो दुर्जेयो दुर्भगोदयः दण्डिदाहो दानवारिर्देवेन्द्रस्त्वरिमर्दनः देवासुरगुरुर्देवो देवासुरनमस्कृतः देवासुरमहामन्त्रो देवासुरमहाश्रयः देवाधिदेवो देवर्षिदेवासुरवरप्रदः देवासुरेश्वरो देव्यो देवासुरमहेश्वरः सर्वदेवमयो दण्डो देवसिंहो दिवाकरः दम्भो दम्भो महादम्भो दम्भकृद्दम्भमर्दनः दर्पघ्नो दर्पदोद्धप्तो दुर्जयो दुरतिक्रमः देवनाथो दुराधर्षो दैवज्ञो देवचिन्तकः दक्षारिर्देवपालस्य दुःखदारिद्र्यहारकः आध्यात्मयोगरतो निरतो धर्मशत्रुधनुर्धरः धनाधिपो धर्मचारी धर्मधन्वा धनागमः ध्येयोग्रधुर्यो धात्रीशो धर्मकृद्धर्मवर्धनः जानाधारो धनञ्जयो धर्मपूज्यो धधूर्जटिः धर्मधामा धनुर्धन्यो धनुर्वेदो धरातिपः अनन्तदृष्टिरानन्दो नियमो नियमाश्रयः नलो नलो नागभुजो निदाज्यो नीललोहितः अनादिमध्यनिधनो नीलकण्ठो निशाचरः अनघो नर्तको नेता नियतात्मा निजोद्भटः ज्ञाननित्यप्रकाशात्मा निवृतात्मा नधीधरः नीतिः सुनीतिरुन्मत्तो उत्तमस्त्वनिवारितः अनादिनिधनोऽनन्तो निराकारो नभोगतिः नित्यो नियतकल्याणो न गोनिः श्रेयः सालयः नक्षत्रमालिनि नाकेशो नागहारः पिनाकधृक् न्यायनिर्वाहको न्यायो न्यायगम्यो निर्जनः निरावरणविज्ञानो नरसिंहो निपातनः नन्दी नन्दीश्वरो नग्नो नग्नब्रह्मधरो नरः धर्मदो निरहकरो निर्मोहो निरुपद्रवः निष्कण्टकः कृतानन्दो निर्व्याजो व्याजमर्दनः अनघो निष्कलो निष्ठो नीलग्रीवो निरामयः अनिरुद्धस्त्वनाद्यन्तो नैकात्मा नैककर्मकृत् नगरेता नगे नन्दीत्यानन्द धनवर्धनः योगी वियोगी खट्वांगी खड्गी शृंगी खरी गरी रागी विरागी सम्रागी त्यागी गौरी वरांगदे डमरूमरुक व्याघ्रहस्ताग्रश्चंद्र खंडभृत् तांडवाडंबर रुचिरुंड पंडितः परमेश्वरः पशुपतिः पिनाकी पुरशासनः पुरातनो देवकार्यः परमेष्टिपरायणः पंचविंशतितत्त्वज्ञः क्षयज्ञ प्रभञ्जनः पुष्करञ्च परं ब्रह्म पारिजातः परात्परः प्रतिष्ठितः प्रमाणज्ञः प्रमाणं परमन्तपः च ब्रह्म समुत्पत्तिः परमात्मा परावरः पिनाकपाणिः प्रांशश्च प्रत्ययः परमेश्वरः प्रभाकरः प्रत्ययश्च प्रणवश्च पुर्जयः
पवित्रपाणिः पापारिः प्रतापार्चिरपान्निधिः पुलस्यः पुलहोगस्यो पुरुहूतः पुरुष्टुतः पद्माकरः पर्जतिः परापरफलप्रदः परापराज्ञः परदः परशत्रुः परम्पदः पूर्णः पूरयिता पुण्यः पुण्यश्रवणकीर्तनः पुरन्दरः पुण्यकीर्तिः प्रमादी पापनाशनः परशीलः परगुणः पाण्डुरागपुरन्दरः परार्धवृत्तिः प्रभवः पुरुषः पूर्वजः पिता पिङ्गलः पवनः प्रेक्षः प्रतप्तः पूषदन्तः परमार्धगुरुः प्रीतः प्रीतिमांसप्रतापनः पराशरः पद्मगर्भः परः परपुरजयः उपद्रवः पद्मकरः परमार्धैकपण्डितः महेश्वरो महादेवो मुद्गलो मधुरो मृदुः मनस्सायी महायोगी महाकर्मा महौषधं महर्षिः कपिलाचार्यो मृगव्याधो महाबलः महानिधिर्महाभूतिर्महानीतिर्महामतिः महाहृदो महागर्तो महाभूतो मृतोपमः अमृतांशो मृतपुर्मरीचिर्महिमालयः महातमो महाकायो मृगबाणार्पणोमलः महाबलो महातेजो महायोगी महामनः महामायो महासत्वो महानादो महोत्सवः महाबुद्धिर्महावीर्यो महाशक्तिर्महाज्योतिः उन्मत्तकीर्तिरुन्मत्तो माधवी नमितो मतिः महाशृङ्गोऽमृतो मन्त्रो माङ्गल्यो मंगलप्रियः अमोघदण्डो मध्यश्चो महेन्द्रो मौघविक्रमः अमेयोरिष्टमधनो मुकुन्दस्त्वमयाचलः मातामहो मातर्विसा मणिपूरो महाशयः महाश्रयो महागर्भो महाकल्पो महाधनुः मनोजवो मानी मेरुमेजो मृदो मनुः महाकोशो महाज्ञानी महाकालः कलिप्रियः महाभटुर्महात्यागी महाकोशो महागतिः शिखंडी कवची शूली जटी मुंडी च कुंडली मेखली कंचकी खंडी माली मायी महामणिः महेश्वासो महीभर्ता महावीरो महीभुजः मखकर्ता मखध्वंसी मधुरो मधुरप्रियः ब्रह्मसृष्टिर्ब्रह्मवीर्यो बाणहस्तो महाबली कालरूपो बलोन्मादी ब्रह्मण्यो ब्रह्मवर्चसी बहुरूपो बहुमायो ब्रह्म विष्णु शिवात्मकः ब्रह्मगर्भो ब्रह्मज्योतिर्बृहत्तरः बीजाध्यक्षो बीजकर्ता बीजांगो बीजवाहनः ब्रह्मविदो ब्रह्मज्योतिर्बृहस्पतिः बीजबुद्धिर्ब्रह्मचार्य ब्रह्मण्यो ब्राह्मणप्रियः युगादिकृद्युगावर्तो युगाध्यक्षो युगापः यज्ञो यज्ञपतिर्यज्वा यज्ञांगो यज्ञवाहनः योगाचार्यो योगगम्यो योगी योगस्य योगवित् योगांगो योगसारंगो यक्षो युक्तिर्यमो यमी रौद्रो रुद्र ऋषि राहु रुचिर्त्वं रणप्रियः अरोगो रोगहारी च रुधिरो रुचिर्गादि लोहिताक्षो ललाटाक्षो लोकदो लोककारकः लोकबन्धुर्लोकनाथो लक्षणज्योतिर्लक्षणः ज्ञोधलक्षणः लोकमायो लोककर्ता लौल्यो ललित एव च वरीयानो वरदो वंजो विद्वान् विश्वामरेश्वरः वेदांतसार संदेहो वीतरागो विशारदः विश्वमूर्तिर्विश्ववेद्यो वामदेवो विमोचकः विश्वरूपो विश्वपक्षो वागीशो वृषवाहनः वृष्काध विशालाक्षो विश्वदीप्तिर्विलोचनः विलोको विश्वदृग् विश्वो विजितात्मालयः पुमान् व्याघ्रचर्मधर्गो वा धरोगा मायैकविधिर्विभुः वर्णाश्रम गुरुवर्णी वरदो वायुवाहनः विश्वकर्मा विनीतात्मा वेदशास्त्रार्थतत्त्ववित् वसुर्वसु मनाव्यालो विरामो विमदः कविः विमोचकस्य विजयो विशिष्टो वृषवाहनः विज्येशो विबुधो वादी वेदांगो वेदवुन्मुतिः विश्वेश्वरो वीरभद्रो वीरासन विधिर्विराट व्यवसायो व्यवस्थानः वीरचूडामणिर्वरः वालखिल्यो विश्वदेहो विरामो वसुदो वसुः विरोचनो वररिचुर्वेद्यो वाचस्पतिर्गतिः विद्वत्तमो वीतभयो विश्रुतिर्विमलोदयः वैवस्वतो वसिष्ठश्च विभूतिर्विगतज्वरः विश्वहर्ता विश्वगोप्ता विश्वामित्रो द्विजेश्वरः विश्वोत्पत्तिर्विश्वसहो विश्वावासो वसुस्रवा विश्वरूपो वज्रहस्तो विपाको विश्वकारकः वृषदर्शो व्यासकल्पो विसल्पो लोकशल्यहृत विरूपो विकृतो वेगी विर्चर्विष्टर स्रवाः अव्यक्तलक्षणो व्यक्तो व्यक्ताव्यक्तो विसाम्पतिः विबुद्धोग्रकरो वेदो विश्वगर्भो विचक्षणः विष्माक्षो विलोमाक्षो वृषभो वृषवर्धनः वित्तप्रदो वसन्तश्च विवस्वान् विक्रमोत्तमः
वेद्यो वैद्यो विश्वरूपो विविक्तो विश्वभाजनं विषयश्चो विविक्तश्चो विद्याराशिर्वियत्प्रियः शिवः सर्वः सदाचारः शम्भुरीशान ईश्वरः श्रुतिधर्मान् संवादी सहस्राक्षः सहस्रपात् सर्वज्ञ सर्वदेवस्यस्करः शूलधारकः सुशरीरः स्कन्दगुरुः श्रीकण्ठः सूर्यतापनः ईशानो निलयः स्वस्ति सामवेदस्तधर्ववित् नीतिः सुनीतिः श्रद्धात्मा सोमः सोमतरः सुखी सोमपामृतपः सौम्यः सूत्रकारः सनातनः शाखो विशाखो संभाव्यः सर्वदः सर्वगोचरः सदाशिवः समावृत्तिः सुकीर्तिः छिन्नसंशयः सर्वावासः सदावासः सर्वायुधविशारदः सुलभः सुव्रतः शूरः शुभविग्रहः सुवर्णांगः स्वात्मशत्रुः शत्रुजित् शत्रुतापनः शनिः सूर्यः सर्वकर्मा सर्वलोकप्रजापतिः सिद्धः सर्वेश्वरः स्वस्तिः स्वस्तिकृत् स्वस्तिभूस्वधा वसुर्वसुमनासच्यः सर्वपाप हरोहरः सर्वाधिः सिद्धिदः सिद्धिः सत्त्वावासः चतुष्पदः संवत्सरकरः श्रीमान् शान्तः संवत्सरः शिशुः स्पष्टाक्षरः सर्वहारी संग्रामः समराधिकः इष्टो विशिष्टः शिष्टेष्टः सुभदः सुलभायनः सुब्रह्मण्यः सुरगणो सुरशरण्यः सुधापतिः शरण्यः शाश्वतः स्कन्दः शिपिविष्टः शिवाश्रयः संसारचक्रभृत्सारः स्करः सर्वसाधकः शस्त्रं शास्त्रं शान्तरागः सविता सकलागमः सुवीरः सत्पदाचारः षड्विंशः सप्तलोकधृक् सम्राट् सुवेशः शत्रुघ्नोऽसुरशत्रुः सुबोधयः समर्थः सुगतः शक्रः सज्जोगी सदसन्मयः शास्त्रनेत्रं मुखं श्मश्रु स्वाधिष्ठानं षडाश्रयः अभूः सत्यपतिर्वृद्धः शमनः शिखिसारथिः सुप्रतीकः सुवृद्धात्मा वामनः सुखवारिधिः सुखानीडः सुनिष्पन्नः सुरभिः सृष्टिरात्मकः सर्वदेवमयः शैलः सर्वशस्त्रप्रभञ्जनः शिवालयः सर्वरूपः सहस्रमुखनासिका सहस्रबाहुः सर्वेषां शरण्यः सर्वलोकधृक् इंद्रेशः सुरसव्यासः सर्वदेवतोत्तमः शिवध्यानरतः श्रीमान् शिखिश्री चण्डिकाप्रियः श्मशाननिलयः सेतुः सर्वभूतमहेश्वरः सुविशिष्टः सुराध्यक्षः सुकुमारः सुलोचनः सकलः स्वर्गतः स्वर्गः सर्गः स्वरमयः स्वनः सामगः सकलधारः सामगानप्रियः शिचिः सद्गतिः सत्कृतिः शान्त सद्भूतिः सत्परायणः शुचिस्मितः प्रसन्नात्मा सर्वशस्त्रमृतांबरः सर्ववासः स्तुतस्त्वष्टा सत्यव्रतपरायणः श्रीवल्लभः श्रीवारंभः शान्तभद्रः सुमानसः सत्यवान् सात्विकः सत्यः सर्वजित् श्रुतिसागरः सहस्रार्ची सप्तजिह्वः सप्तावरमुनीश्वरः संसारसारथिः शुद्धः शत्रुघ्नः शत्रुतापनः सुरेशः शरणं शर्मा सर्वदेवः सत्गातिः सद्धृतोव्रतसिद्धिश्च सिद्धिदः सिद्धिसाधनः शान्तबुद्धिः शुद्धबुद्धिः स्रष्टोस्तो स्तास्तवप्रियः रसज्ञः सर्वसारज्ञः सर्वसत्त्वावलम्बनः स्थूलः सूक्ष्मः सुसूक्ष्मश्च सहस्राक्षः प्रकाशकः सारमेयानुगः शुभ्रूः प्रौढबाहुः सहस्रधृक् गृहात्मको रुद्ररूपी वषट् स्वरमय शशि आदित्यः सर्वकर्ता च सर्वायुः सर्वबुद्धिदः संहृष्टस्तु सदा पुष्टो घर्घुरो रक्तलोचनः पादुका सिद्धिदः पाता पारुष्या विनिषूदनः अष्टसिद्धिर्महासिद्धि परः सर्वाभिचारकः भूतवेतालघाती च वेतालानुचरो रविः कालाग्निः कालरुद्रश्च कालादित्यः कलामयः कालमाली कालकण्ठस्त्रिपुरान्तकः सर्वाभिचारी हन्ता च तथा कृत्या निषूदनः आन्त्रमाली घण्डमाली स्वर्णाकर्षणभैरवः नाम्नां सहस्रं दिव्यानां भैरवस्य महात्मनः मया ते कथितं देवि रहस्यं सर्वकामदं भैरवस्य वरारोहे वरं नाम सहस्रकं पठते पाठयेज्यस्तु शृणुयात्सु समाहितः न तस्य दुरितं छिन्न मार्य भयमेव च न च भूतभयं छिन्न रोगाणां भयं तथा न पातकात् भयं चैव शत्रुतो न भयं भवेत् मार्य भयं चोरभयं नाग्निव्याघ्रादिजं भयम् औत्पातिकं महाघोरं पठते यो विलीयते दुःस्वप्नजे राजभये विपत्तौ घोरदर्शने स्तोत्रमेतत् पठे
द्विद्वान् सर्वदुःखौघनाशनं सर्वप्रशम मायाति सहस्र परिकीर्तनात् एककालं द्विकालं वा त्रिकालम् अधवासिनी पठेज्जो नियताहारः सर्वसिद्धि च विन्दति भूमिकामो भूतिकामः षण्मासं च जपेत् सुधि प्रतिकृत्या विनाशार्थं जपेत् त्रिशतमुत्तमम् मासत्रयेन सर्वेषां रिपूणाम् अन्तको भवेत् मासत्रयं जपेद्देवी निश्चलमानसः धनं पुत्रां तदाधारां प्राप्नुयात् नात्र संशयः महाकारागृहे बद्धपिशाचैः परिवारितः निगडैः शृङ्खलाभिश्च बन्धनं परमं गतः पठेद्देवी दिवारात्रौ सर्वान् कामान् नवाप्नुयात् शतमावर्तनाद्देवी पुरश्चरणमुच्यते यं यं कामयते कामं तं तं प्राप्नोति निश्चितं सत्यं सत्यं पुनः सत्यं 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 पुनः पुनः सर्वकामः प्रदो देवी भैरवः सर्वसिद्धिदः सत्कुलीनाय शान्ताय ऋषये सत्यवादिना स्तोत्रदानात्सु प्रहृष्टो भैरवो भून्महेश्वरः इति श्री उड्डामरे तंत्रे उमामहेश्वर संवादे कालभैरव सहस्रनाम स्तोत्रं संपूर्णम्। ओम सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति।